ऋषिगणाः प्रीयन्तां विष्णुरोगासुरे देवाश्च प्रीयन्तां आदित्यपुरोगासुरे ग्रहाः प्रीयन्तां श्रेष्ठदास्याटकेरदैज्ञः दक्षिणाश्च प्रीयन्तां ब्रह्मज्ञायनीं साङ्गां सायुधां समाहनां कात्यायनीमावाहयामि ग्रहमावाहयामि स्थिरो भव केन्द्रमत्पयवाहितं यथाचार्याते अभिवस्वतस्यात् मात्रमे पठिकोणमा ओम बालरविद्युतबिन्दुप्रीताम् ओम नारिकेलसमद्भूता त्रिनेत्रहर संहिता शिखया दुरितं सर्वं पापं पीडां च मे नुता पापं पीडां च मे नुता नारिकेलसमद्भूता त्रिनेत्रहर संहिता शिखया दुरितं सर्वं मङ्गलानि भवन्तु आनन्दकर्पूर नीराजनं दर्शयामि नमः अनन्तरं शुद्ध आचमनं समर्पयामि नमः అదంట కూడా ఇచ్చి ఇక్కడ ఉంది విజయ నీ భక్తులైనాము